नमः सर्वेभ्यः। अत्र पश्यन्तु सर्वे, प्रातःकाले पूजाद्वारा तथा गुरुवर्यस्य आशीर्वादेन अस्माकं संस्कृतसम्भाषणशिबिरस्य प्रारम्भः भवति। अनन्तरम् अत्र सामूहिकवर्गः अपि प्रचलति। सामूहिकवर्गे भगवद्गीता, उपनिषत्, वेद, प्रार्थना, संस्कृतगीतानि इत्यादीनि अत्र शिक्षकैः बोध्यन्ते। अनन्तरम् अत्र अनेके शिक्षकाः अपि संस्कृतसम्भाषणशिक्षणं बोधयन्ति। अनन्तरं भिन्नभिन्नकक्षासु अत्र पश्यन्तु, भिन्नभिन्नकक्षासु अपि संस्कृतसम्भाषणशिक्षणं प्रदीयते। अत्र केचन छात्राः तु शिक्षकेभ्यः संस्कृतशिक्षणं प्राप्य लघुछात्रेभ्यः ते एव बोधयन्ति। तथा भारतीयसंस्कृति अनुसारम् अत्र छात्राः सर्वे मठस्य प्रसादं नाम भोजनम् अधः उपविश्य एव कुर्वन्ति। अनन्तरं कक्षासु अपि भिन्नभिन्नगतिविधयः अपि अत्र प्रचलन्ति। तथैव छात्राः शारीरिकविकासार्थम् अनेकाः क्रीडाः बहु उत्साहेन क्रीडन्ति। अत्र पश्यन्तु कथं क्रीडन्तः सन्ति इति। धन्यवादाः।